ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु रक्ताद्यर्थकप्रकरणे भवामः। अस्माकं क्रमे अस्य रक्ताद्यर्थकप्रकरणस्य तत्र विंशः पाठः गतपाठः सम्पन्नः। तस्मिन् विंशे पाठे वयम् आदौ तत्र तदधीते तद्वेद इति सूत्रस्थं विचारं कृतवन्तः। तस्य उदाहरणं, तस्य अर्थः, उदाहरणञ्च व्याकरणमधीते वेद वा वैयाकरणः इति तस्य उदाहरणम् अस्माभिः दृष्टम्, अर्थः अपि दृष्टः। किञ्च व्याख्यात्रा उक्तः अध्ययनवेदनयोः कश्चन अर्थभेदः अपि अस्माभिः पठितः। नाम अधीते इति भिन्नं, वेत्ति इति च भिन्नम्, अनयोः कश्चन भेदः भवति इति अस्माकं कृते बोधितं। ततः परम् अस्माभिः सूत्रं पठितं, क्रतूक्ताद् सूत्रान्तात् ठक् इति। तत्र तदधीते तद्वेद इत्यर्थयोः क्रतु नाम क्रतुवाचकाः ये शब्दाः तेभ्यः, उक्तादिगणे पठिताः ये शब्दाः तेभ्यः, सूत्रान्तेभ्यश्च शब्देभ्यः तदेव तदधीते तद्वेद इत्यस्मिन् अर्थे तत्र प्रत्ययः भवति। नाम ठक् इति प्रत्ययः भवति। अणः अयम् अपवादः अस्माभिः आरब्धः। तत्र क्रतुविशेषवाचिनामेव अत्र ग्रहणं भवति, न तु क्रतुशब्दस्य। अन्यथा क्रतुशब्दस्य उक्तादिगणे एव पाठं करोति स्म इति कृत्वा तत्र नाम क्रतुविशेषवाचकाः ये शब्दाः सन्ति तेभ्यः मुख्यार्थेभ्यः वेदितरि नाम वेदिता इत्यस्मिन् अर्थे, नाम यज्ञविधानादीनां वेत्ता इत्यस्मिन् अर्थे। अपि च तत्प्रतिपादकग्रन्थेभ्यः तु अध्येतरि नाम तत्प्रतिपादकग्रन्थाः ये वर्तन्ते यज्ञविधानस्य वा अथवा क्रतुविज्ञानस्य प्रतिपादकाः ये ग्रन्थाः वर्तन्ते तेषाम् अध्येतरि अर्थे तत्र ठक् प्रत्ययः भवति। तेन अस्माभिः आग्निष्टोमिकः वाजपेयिकः इति उदाहरणं साधितम्। ततः तत्र उक्तशब्दविषये विशिष्टा चर्चा कृता। तत्र भाष्यस्य मुख्यार्थात् उक्तशब्दात् ठगणो नेष्येते इति वचनम् आदाय तत्र गौणादेव ठक् प्रत्ययः भवति इति तत्र अभिप्रायः ज्ञातः। तत्र उक्तं सामविशेषः भवति। तल्लक्षणपरः ग्रन्थः लक्षणया उक्तम् इति भवति। तत्र च उक्तशब्दस्य गौणत्वेन प्रयोगः इति कृत्वा तादृशम् उक्तम् अधीते वेद वा यः सः औक्थिकः भवति इति अपि अस्माभिः तत्र पठितम्। मुख्यार्थात् तु ठगणो नेष्यते इति यदुक्तं तत्र भाष्ये तु ठग् नेष्यते इत्येव अस्ति इति व्याख्यात्रा उक्तम्। अण अपि नेष्यते इति तु भाष्येनोक्तम् इति व्याख्यातुः वचनं दृष्टम्। एतावत् पठित्वा तदनन्तरम् उक्तादिगणे पठितः न्यायशब्दः, वृत्तिशब्दः, लोकायतशब्दः, नाम अन्येपि शब्दाः वर्तन्ते, परन्तु कतिपये शब्दाः अत्र स्वीकृताः। तेभ्यः तदधीते तद्वेद इत्यस्मिन् अर्थे क्रमशः नैयायिकः, वार्तिकः, लौकायतिकः इत्यादीनि उदाहरणानि अस्माभिः साधितानि इति एतावान् विषयः गतपाठस्य तत्र गतपाठे अस्माभिः पठितः। तत्र गतपाठस्य अन्ते या पङ्क्तिः अस्माभिः पठिता सा पङ्क्तिः एवम् आसीत्। इतः आरभ्य न्यायमिति अधीते वेदवेतिशेषः नैयायिक इति ठकि ऐजागमः, वृत्तिमिति अधीते वेदवेत्तिशेषः, अधीते वेद
वृत्तिम् अधीते वेदवेति शेषः तदनन्तरं वार्तिक इति ठकि आदिवृद्धौ रपरत्वम् एतावान् विषयः च तत्र तदेव मूलानुगुणः तावानेव विषयः व्याख्यायामपि अस्माभिः गते पाठे स्पृष्टः इत्यर्थः। समीचीनं। ततः अधुना अग्रे नाम कृतूक्तादिसूत्रस्थः एव अवशिष्टः विषयः अस्माभिः चिन्तनीयः वर्तते। तत्र क्रतुशब्दविषये सर्वमपि ज्ञातं, तत्र उक्तशब्दविषये ज्ञातम्, उक्तादिगणे पठितानां शब्दानामपि केषाञ्चन उदाहरणानि दृष्टानि। इदानीं सूत्रान्तानां विषये अग्रे वक्ष्यते। एवञ्च अस्य तत्र अस्माकं तद्धितेषु रक्ताद्यर्थकप्रकरणस्य अधुना एकविंशतितमः पाठः अथवा एकविंशः पाठः आरब्धः भवति। सम्यक् भवतु। तर्हि अस्मिन् एकविंशे पाठे अग्रे सरामः। किं कथयति व्याख्याता साङ्ग्रहसूत्रिक इति। मूले उक्तं पश्यन्तु, साङ्ग्रहसूत्रिका इति। परन्तु तत्र एकं वार्तिकम् अस्ति। अयं तु साक्षात् उदाहरणं प्रति आगतः। मूले एकं वार्तिकम् अस्ति। तद् वार्तिकं नाम सूत्रसम्बद्धं तद् वार्तिकं भवति। तद् वार्तिकम् अस्माभिः आदौ पठनीयं वर्तते। तद्वार्तिकम् एवं किं सूत्रान्तात् त्वकल्पादेरेवेष्यते इति। तस्य नाम वार्तिकस्य पदच्छेदः आदौ द्रष्टव्यः, ततः परं तस्य अर्थः कर्तव्यः। वार्तिके अस्मिन् प्रथमं पदं भवति सूत्रान्तात् इति। द्वितीयं पदं भवति तत्र तु। सूत्रान्तात् तु द्वितीयं पदं तु इति अव्ययं वर्तते। बहुषु विभिन्नेषु अर्थेषु तु इति अव्ययं तत्र उपयुज्यते। तच्च अस्माभिः बहुत्र सूत्रेषु पूर्वम् अपि पठितं वर्तते। अस्तु, अत्रानुनासिकः पूर्वस्य तु वा इत्यत्र वा, नाव्ययीभावा ततोऽन्त्वपञ्चम्याः इत्यत्र वा, एतादृशानि बहूनि सूत्राणि आगतानि येषु अस्माभिः तु इति अव्ययं पठितं। तस्य अर्थः अपि अस्माकं स्पष्टः अस्ति। भवतु। अग्रिमं पदम् अकल्पादेः इति। ततः अग्रिमं पदम् एव, ततः अग्रिमं पदम् इष्यते। विग्रहः नाम अत्र विद्यमानानां समस्तपदानां विग्रहः द्रष्टव्यः। तत्र सूत्रान्तात् कथं विग्रहः, अर्थात् सूत्रम् अन्ते यस्य तत् सूत्रान्तं, तस्मात् सूत्रान्तात् तु इति अव्ययम् अकल्पात् क्षन्तव्यः अकल्पादेः इति। सूत्रान्तः शब्दः, अस्य विग्रहः कथं, कल्पः आदौ यस्य सः कल्पादिः, तस्य कल्पादेः, न कल्पादेः अकल्पादेः इति। नाम सूत्रान्तात् इत्यस्य एव विशेषणमस्ति एतत्। किम् अकल्पादेः नाम सूत्रेण उक्तं। केन सूत्रेण? कृतूक्तात् सूत्रान्तात् ठक् इत्यनेन किम् उक्तं, नाम सूत्रान्तेभ्यः ठक् प्रत्ययः भवतु, तदधीते तद्वेद इत्यस्मिन् अर्थे। परन्तु तत्र तादृशः सूत्रान्तः शब्दः यस्य पूर्वपदम् अथवा आदिपदं कल्प इति शब्दः भवति। तस्मात् तादृशात् कल्पादेः सूत्रान्तात् तत्र ठक् प्रत्ययः न भवति इत्युच्यते। तत्र तु अण एव भवति इति।
तत्प्रत्युदाहरणे स्फुटीभविष्यति। अतः तत्र सूत्रान्तात् तु अकल्पादेः एव इष्यते, तत्र एवकारः नाम कल्प इति पदं सुतरां सूत्रशब्दात् पूर्वं नापेक्षितं यदि ठक् प्रत्ययः कर्तव्यः सूत्रान्तात् इति। इष्यते, इष्यते इति क्रियापदं भवति, कर्मणि लकारः अस्ति अत्र लट् इति वयं जानीमः। अतः तस्य नाम अस्य वार्तिकस्य प्रयोजनम् उदाहरणेषु अपि प्रत्युदाहरणेषु अपि अनुपदमेव स्फुटीभविष्यति। तर्हि उदाह्रियते, किम् उदाह्रियते? साङ्ग्रहसूत्रिकः, साङ्ग्रहसूत्रिकः इति उदाह्रियते। तत्र साङ्ग्रहसूत्रिकः इत्यत्र साङ्ग्रहसूत्र इत्यस्मात् ठक् प्रत्ययः कर्तव्यः। कथं विग्रहः? पश्यन्तु, व्याख्याता कथयति, सङ्ग्रहाख्यं सूत्रम् अधीते वेत्ति वा, एवं विग्रहः। सङ्ग्रहाख्यं सूत्रं सङ्ग्रहसूत्रम् एवं खलु। सङ्ग्रहाख्यम् अत्र उत्तरपदलोपः अवगन्तव्यः, आख्य इत्यस्य लोपः। सङ्ग्रहः आख्या यस्य, आख्या नाम नाम, अभिधानं। सङ्ग्रह आख्या यस्य सूत्रस्य, तत्सूत्रं सङ्ग्रहाख्यम् इति। अतः तादृशं सङ्ग्रहाख्यं सूत्रम् अधीते यः पठति अथवा वेत्ति, यः जानाति, तस्मिन् अर्थे सङ्ग्रहसूत्र इति अस्मात् शब्दात् ठक् प्रत्ययः भवति। केन? कृतूक्तात् सूत्रान्तात् ठक्। अपि च वार्तिकेन यदुक्तं तदपि अस्ति अत्र। वार्तिकेन किमुक्तं? सः सूत्रान्तः शब्दः कल्पादिः न स्यात्। वयमत्र पश्यन्तः स्मः, सङ्ग्रहसूत्र इति शब्दः सूत्रान्तः अस्ति सत्यं, कल्पादिः नास्ति। अयं तु सङ्ग्रहशब्दादिः अस्ति। अतः अत्र ठक् भविष्यति, भवति। सङ्ग्रहसूत्र ठक्, कित्वाद् आद्यवयवः। साङ्ग्रहसूत्र इक, इक अलोपः यस्य चैत्यनेन, साङ्ग्रहसूतृ इक, साङ्ग्रहसूत्रिका। सुप्रत्ययः सस्य ऋत्वे विसर्गे सति साङ्ग्रहसूत्रिकः इति रूपं तत्र सिद्धं भवति इति। समीचीनम्। एवमेव अन्यानि अपि अत्र उदाहरणानि अर्हन्ति भवितुं। तत्र वृत्तिकारः कथयति किम्? अन्यदपि उदाहरणं ददाति। योगसूत्रम् अधीते वेद वा यौगसूत्रिकः। अत्रैव अपि अस्माभिः स्वकीयशास्त्रे अपि उदाहरणानि वक्तुं शक्यन्ते। पाणिनीयसूत्राणि अधीते वेत्ति वा पाणिनीयसूत्रिकाः। अतः वयं सर्वेपि के स्मः? वयं पाणिनीयसूत्रिकाः वर्तामहे। एवमेव वेदान्तसूत्राणि अधीते वेत्ति वा वैदान्तसूत्रिकः, एवं खलु। एवं रीत्या तत्र अस्माभिः द्रष्टव्यम्। वेदान्तसूत्रिकः इत्यत्र तदेव सूत्रान्तत्वं चेत् ठगेव भवति, नास्ति अन्यस्य अवकाशः इति दृढं ज्ञातव्यम्। वैदान्तसूत्रिकः काल्पसूत्रिकः इति न भवति, तस्य तु निषेधः कृतः एव वर्तते। एवमेव वृत्तौ अन्यदपि उदाहरणं दृश्यते। गौभीलीयगृह्यसूत्रिकः, गौभीलीयगृह्यसूत्रं किमपि वर्तते, तस्मात् तद् गौभीलीयगृह्यसूत्रम् अधीते वेत्ति वा इति गौभीलीयगृह्यसूत्रिकः। एवं श्रौतसूत्रम् अधीते इति श्रौतसूत्रिकः इति। जैमिनीसूत्राणि अधीते जैमिनीसूत्रिकः। तानि तत्तत् सूत्रान्तः शब्दः द्रष्टव्यः। एकमेव अवधानं कर्तव्यम्, आरम्भे कल्पशब्दः न स्यात्, अन्यथा तादृशात् सूत्रान्तात् ठकप्रत्ययः तदधीते तद्वेत्ति इत्यस्मिन् अर्थे शक्यः विधातुम्। समीचीनम्। अग्रे कथयति।
तत्र व्याख्याता अग्रे किञ्चित् अग्रे एव गतवान्, ततः पूर्वं मूले यः विषयः अस्ति तं विषयं वयम् आदौ पठामः। प्रत्युदाहरणं ददाति। प्रत्युदाहरणं पश्यन्तु किं कथयति। अकल्पादेः किं काल्पसूत्रः। कल्पसूत्राणि अधीते वेत्ति वा। कल्पसूत्राणि पठति, नाम कल्पसूत्राणि अधीते, नाम कल्पसूत्राणाम् अध्ययनं यः करोति अथवा जानाति यः तत्रत्यं विषयं, सः काल्पसूत्रः भवति। तत्र वार्तिकनिषेधद्वारा सूत्रान्तात् त्वकल्पादेरेवेष्यते इति वार्तिकनिषेधद्वारा तत्र तन्नाम अस्माभिः अणप्रत्ययः एव कर्तुं शक्यते, ठक् प्रत्ययः न भवति। अतः अणि सति कल्पसूत्र अण् आदिवृद्धिः, काल्पसूत्र अकारस्य लोपः, काल्पसूत्र अकाल्पसूत्र सुप्रत्ययः सस्यऋत्वे विसर्गे सति काल्पसूत्रः इति सिद्ध्यति। समीचीनम् इति एतद् वार्तिकगतः विशेषः अत्र अस्ति। मन्ये सूत्रस्थः नाम कृतूक्तात् सूत्रान्तात् ठक् इति सूत्रस्थः विशेषः अपि अत्र सम्पन्नः भवति, परन्तु तदधीते तद्वेद इत्यस्मिन् अर्थे तत्र अन्यानि अपि वार्तिकानि सन्ति, तानि वार्तिकानि अस्माभिः अत्र पठनीयानि वर्तन्ते। तत्र कथयति वार्तिकम्, अग्रे वार्तिकमस्ति। विद्यालक्षणकल्पान्तात् चेति वक्तव्यम् इति। विद्यालक्षणकल्पान्तात् इति तत्र एकं पदं भवति, पञ्चमीविभक्तेः एकवचनं। च इति अव्ययपदम्, इति अव्ययपदम्। इति तत् अव्ययपदमेव भवति। वक्तव्यमिति प्रथमान्तं। कः अर्थः अथवा आदौ विग्रहः द्रष्टव्यः कस्य, विद्यालक्षणकल्पान्तात्। एवं खलु, विद्या च लक्षणञ्च कल्पश्च, विद्यालक्षणकल्पाः कल्पं इतरेतरयोगद्वन्द्वः समाश्रीयते। तस्मात् विद्यालक्षणकल्पान्तात् इति। च इति वक्तव्यं। कः वक्तव्यः? ठक् वक्तव्यः। नाम अस्मिन् सूत्रे एव इदं वार्तिकं पठितम्, अतः ठकः एव अनुवर्तनमत्र बोध्यम्। तत्र उच्यते नाम व्याख्यात्रा वार्तिकस्य अर्थः उच्यते। किं कथ्यते पश्यन्तु। विद्यालक्षणकल्प एतदन्तादपि उक्ते अर्थे ठगित्यर्थः इति। विद्यालक्षणकल्प एते अन्ते भवन्ति येषां शब्दानाम् अथवा यस्य शब्दस्य तदन्तादपि उक्ते अर्थे, नाम कः अर्थः उक्तः, कः अर्थः प्रचलति, तदधीते तद्वेद इति। उक्ते अर्थे ठगित्यर्थः, नाम ठक् प्रत्ययो भवति इत्यर्थः। सम्यक्। ततः अग्रे तत्र उदाह्रियते। पश्यन्तु, तत्र उदाहरणानि व्याख्यात्रा न चर्चितानि, अस्माभिः उदाहरणेषु चर्चा कर्तव्या वर्तते। तत्र उक्तम् उपरि पश्यन्तु। वायसविज्जिकः इति तत्र उच्यते। तत्र वायससम्बद्धा विद्या, वायसविद्या अथवा वायसानां विद्या, वायसविद्या इति तत्र विग्रहः कर्तव्यः। वायसः नाम काकः, एवं खलु इति। अथवा पक्षिणः अपि वायसशब्देन सामान्यतया गृह्यन्ते। अतः वायसनिमित्ता विद्या वायसविद्या, अथवा वायसानां विद्या वायसविद्या, अथवा वायसपरिज्ञानार्थः विद्या वायसविद्या। कथञ्चिदपि तत्र समासस्य सङ्गतिः कर्तुं शक्यते, उत्तरपदलोपादिकमपि आश्रयितुं शक्यते। कथं तर्हि विग्रहः? वायसविद्याम् अधीते जानाति वा सः वायसविद्दिकः भवति। एवं किल। तत्र वायसविद्या इत्यस्मात् शब्दात् ठक् प्रत्ययः
भवति। वायसविद्या ठक् एतेन वार्तिकेन आदिवृद्धिः पर्जन्यवल्लक्षणप्रवृत्त्या भविष्यति। वायसविद्या इका, ततः तत्र विद्यमानः यः आ तस्य यस्य चैतन्येन लोपः। वायसविद्य इका, वायसविद्यिका। सम्यक्। सुप्रत्ययः सस्य ऋत्वविसर्गः सति वायसविद्यिकः इति उदाहरणं सिद्धं भवति। एवं खलु। ततः अग्रे अन्यदुदाहरणं दत्तं गौलक्षणिकः इति। तदेव अत्र विग्रहः कथं गोलक्षणम् अधीते वेत्ति वा इति। नाम गवां कानि कानि लक्षणानि भवन्ति। नाम प्रकृते गोलक्षणशब्दः गोलक्षणग्रन्थे लक्षणया, गोलक्षणशब्दः गोलक्षणग्रन्थे लक्षणया बोद्धव्यः। सामान्यतया गोः लक्षणं गोलक्षणं भवति, परन्तु गोः लक्षणानि यस्मिन् ग्रन्थे प्रतिपादितानि सन्ति तस्याः ग्रन्थः अपि अथवा तत्पुस्तकमपि गोलक्षणम् इति लक्षणया तत्र प्रयोगः कर्तुं शक्यते। अथवा ग्रन्थाध्ययनस्य विशेषणम् इदं न स्वीकर्तव्यं, ग्रन्थविशेषस्य विशेषणम् इदं न स्वीकर्तव्यं, तर्हि सामान्येन गोलक्षणानि वा तत्र अस्माभिः स्वीकर्तव्यानि, यानि गवि भवन्ति। तर्हि तानि गोलक्षणानि यः अधीते, नाम कस्यचित् सविधे यः गवां सम्यक्तया चिकित्सादिकं जानाति, गोः कानि कानि लक्षणानि भवन्ति, रुग्णावस्थायां कानि लक्षणानि भवन्ति, तेषां स्वास्थ्यलक्षणानि कानि भवन्ति, तैः किं भुज्यते चेत् तेषाम् आरोग्यं चिरं तिष्ठेत् इत्यादि सर्वं यद् अधीते अथवा यः वेत्ति अर्थात् जानाति सः कः भवति? गौ लक्षणिकः। तर्हि तत्र गोलक्षण इत्यस्मात् शब्दात् ठक् प्रत्ययः, गो लक्षण ठ इकादेशः आदिवृद्धिः अलोपः, गोलक्षण इका गोलक्षणिका, सुप्रत्ययः सस्य ऋत्वविसर्गे सति गोलक्षणिकः इति रूपं सिद्धं भवति। समीचीनम्। ततः आश्वलक्षणिकः इति प्रयोगः अग्रे वर्तते। तत्र तदेव अश्वलक्षणं यः जानाति अथवा अश्वलक्षणं यः अधीते कस्यचित् सकाशात् सः कः भवति? आश्वलक्षणिकः। अतः तत्रापि पश्यन्तु, विद्यान्तस्य एकम् उदाहरणं दृष्टम्, इदानीम् एतद् उदाहरणद्वयं लक्षणान्तस्य वर्तते। अतः वार्तिकेन एव अत्र ठक् विधातव्यः। केन? विद्यालक्षणकल्पान्तात् चेति वक्तव्यम् इति। तर्हि अश्वलक्षणम् अधीते वेत्ति वा यः सः कः? आश्वलक्षणिकः। ठक् प्रत्ययः आदिवृद्धिः अलोपे सति आश्वलक्षणिकः इति रूपं सिद्ध्यति। एवमेव इदानीं कल्पान्तादपि ठक् भवति, एवं खलु? तर्हि तत्र उदाह्रियते पाराशरकाल्पिकः इति। नाम पाराशरेण प्रणीतः यः कल्पग्रन्थः, तादृशस्य पाराशरकल्पग्रन्थस्य अध्ययनं करोति अथवा तं ग्रन्थं यः जानाति सः काल्पिकः भवति। तर्हि तत्र उदाहरणं नैव, उदाहरणं पाराशरकल्पिकः इत्येव साधनीयम्, एवं खलु? यतः उभयपदवृद्धिः तु तत्र न विहिता। अतः प्रकृते अपि च पाठभेदम् अहं पश्यन् अस्मि अन्यत्र पाठे। तत्र पाराशरकाल्पिकः इति नास्ति, पाराशरकल्पिकः इत्येव वर्तते। अतः तदेव पाराशरकल्पम् अधीते वेत्ति वा इत्यस्मिन् अर्थे पाराशरकल्प इत्यस्मात् सूत्रात् अथवा तत्र पाराशरः स्वीकर्तव्यः इत्यपि नास्ति, पराशर इत्यपि स्वीकर्तुं शक्यते। यथा अथवा ऐतिह्यं ज्ञातव्यम्, अत्र इतिहासः ज्ञातव्यः।
पाराशरेण कल्पसूत्राणि लिखितानि वा पराशरेण कल्पसूत्राणि लिखितानि वा पराशरेण अणत्वं भविष्यत्येव। पराशरेण यदि लिखितानि तर्हि पराशरकल्प इत्यस्मात् सूत्रादेव तत्र ठक् प्रत्ययः भविष्यति। तथा चेत् पाराशरकल्पिकः इति उदाहरणं। यद्यपि पाराशरेण यदि लिखितानि तदापि पाराशरकल्पिकः इत्येव उदाहरणं तत्र भविष्यति। परन्तु ऐतिह्यं सम्यक् विज्ञाय केन तानि सूत्राणि लिखितानि, अहम् अत्र पुस्तकान्तरे पश्यन्नस्मि, तत्र पराशरेण एव लिखितानि तत्र इति नाम प्रयोगं दृष्ट्वा ज्ञायते। अतः तेन तत्र विग्रहे पराशरशब्दः एव स्वीकृतः वर्तते, पराशरकल्प इति शब्दः एव स्वीकृतः वर्तते। अतः इति कल्पान्तात् अपि ठक् प्रत्ययस्य उदाहरणम् अस्माभिः दृष्टं, यच्च उदाहरणं विद्यालक्षणकल्पान्तात् चेति वक्तव्यम् इत्यस्य सूत्रस्य अस्ति। समीचीनम्। इत्येतावद् मूले उदाहरणानि उक्त्वा ततः परम् अग्रिमम् अत्र वार्तिकम् आरभ्यते। अग्रिमं वार्तिकम् अत्र इत्थं भवति। किमस्ति पश्यन्तु। मूले अङ्गेति इति व्याख्या कथयति। मूले पश्यन्तु। अङ्गक्षत्रधर्मत्रिपूर्वाद्विद्यान्तान्नेति वक्तव्यम्। पुनः पठामि। क्षन्तव्यः पुनः अङ्गक्षत्रधर्मत्रिपूर्वाद्विद्यान्तान्नेति वक्तव्यम्। तर्हि अत्र पदच्छेदः कर्तव्यः, पदविभागः द्रष्टव्यः। पुनः कथयामि। अङ्गक्षत्रधर्मत्रिपूर्वात् इति एकं पदं वर्तते, पञ्चमी विभक्तेः एकवचनम् अस्ति। विद्यान्तात् इति द्वितीयं पदं वर्तते, पञ्चम्यन्तं वर्तते, एकवचने च वर्तते। न इति अव्ययं वर्तते, इति अव्ययं वर्तते। वक्तव्यमिति तत्र प्रथमान्तं वर्तते। समीचीनम्। अतः तत्र वार्तिकस्य अर्थः द्रष्टव्यः। पश्यन्तु व्याख्याने। अङ्गक्षत्रधर्म खलु त्रि एते त्रयः शब्दाः वर्तन्ते किल। नैव, क्षत्रशब्दः पृथक् अस्ति, धर्मशब्दः च पृथक् वर्तते। व्याख्यात्र मेलयित्वा एव लिखितमस्ति, तथा नास्ति। उदाहरणानि दृष्ट्वा ज्ञायते। क्षत्रधर्मः पृथक् वर्तते, धर्मशब्दः पृथक् वर्तते। अतः अङ्गञ्च क्षत्रश्च धर्मश्च त्रि च। अङ्गक्षत्रधर्मत्रयः पूर्वे अथवा पूर्वः वर्तते यस्य, सः अङ्गक्षत्रधर्मत्रिपूर्वः। तस्मात् अङ्गक्षत्रधर्मत्रिपूर्वात् एवं खलु। अग्रे उक्तं विद्यान्तात्। विद्या अन्ते यस्य तत् विद्यान्तं, तस्मात् विद्यान्तात् इति। एवं किल। अतः तत्र वार्तिकस्य अर्थः द्रष्टव्यः। तदेव किं कथयति व्याख्याता। अङ्गक्षत्रधर्मत्रि एतत्पूर्वकात्, नाम एते ये चत्वारः शब्दाः वर्तन्ते, एतत् शब्दचतुष्टयपूर्वकात्। कस्मात्? विद्यान्तात्, नाम तादृशः शब्दः यस्य उत्तरपदं तु विद्या इत्येव। परन्तु पूर्वपदम् अङ्ग इति वा भवतु, क्षत्र इति वा भवतु, धर्म इति वा भवतु, त्रि इति वा भवतु, एतेषु कश्चन एकः अपेक्षितः। तर्हि तादृशात् विद्यान्तात् शब्दात्, विद्यान्तात् समासात्, नाम समासात् ठक् न इत्यर्थः। तद्विद्यान्तं समासान्तमेव खलु भवति। अतः तस्मात् ठक् प्रत्ययः न भवति, निषेधः उच्यते। एवं किल। नेति वक्तव्यम् इत्युक्तं खलु। नाम गतसूत्रे विद्यान्तानाम् अयं सङ्कोचः वर्तते।
अवगम्यते किल? गतसूत्रे गतवार्तिके क्षन्तव्यः विद्यालक्षणकल्पान्तात् चेति वक्तव्यम् इत्युक्तं खलु, वा न वा? विद्या लक्षणकल्पान्तात् चेति वक्तव्यम् इति खलु उक्तम्। अतः तत्र सर्वेभ्यः अपि विद्यान्तेभ्यः न, तत्र केषाञ्चन निषेधः कृतः, येषां निषेधः कृतः ते एते वर्तन्ते। सम्यक्। तर्हि तत्र पश्यन्तु, क्रमशः उदाहरणानि पश्यन्तु, किम् अग्रे किं कथयति। ततः अणेव, ततः अणप्रत्ययः एव भवति, ठक् न भवति इति। कुतः? ठकः निषेधः कृतः। ठकः निषेधः कृतश्चेत् तर्हि अणः एव तत्र विधानं भवति इत्यर्थः। सम्यक्। अतः अग्रे कथयति त्रिविधा विद्या त्रिविद्या इति। एवं खलु। त्रिप्रकारका विद्या या भवति सा त्रिविद्या इति भवति। नाम तत्र उदाहरणं पश्यन्तु। आदौ आद्यम् उदाहरणम् अस्माभिः साधनीयं वर्तते। त्रिविधा विद्या त्रिविद्या ताम् अधीते वेदवा त्रैविद्यः इति। कथं विग्रहः? मूले एव उक्तः विग्रहः। त्रिविधा विद्या त्रिविद्या। तत्र विधः इत्यस्य लोपः भवति। केन भवति? तदुच्यते व्याख्यात्र। शाकपार्थिवादित्वात् विधः शब्दस्य लोपः इति भावः। नाम शाकपार्थिवादिनां सिद्धये उत्तरपदलोपस्योपसङ्ख्यानम् इति तत्र वार्तिकेन प्रकृते विधः इति शब्दस्य लोपः उच्यते, नाम उत्तरपदस्य लोपः उच्यते। इदं च वार्तिकम् अस्माभिः विस्तरेण पूर्वं पठितम् अस्ति एव। अस्तु, त्रिविधः इति सिद्धं। तर्हि ताम् अधीते, नाम तां त्रिविधां विद्याम् अधीते। अग्रेपि किमपि कथयन् अस्ति, समासविषये चर्चां कुर्वन् अस्ति। किं? नापि तिस्रो विद्या अधीते वेदवेति वा वेदवेति तद्धितार्थे द्विगुः। एवं खलु? तिस्रः विद्याः अधीते वेद वा नैव। ततः पूर्वं किमपि उक्तं खलु? एकां पङ्क्तिमहं त्यक्तवान्, तां पङ्क्तिं पश्यन्तु। तिस्रो विद्याः त्रिविद्याः इति न विग्रहः, नाम अयं विग्रहस्तु न भवति। कः? तिस्रो विद्याः त्रिविद्याः। कुतः न भवति? दिक्सङ्ख्ये संज्ञायाम् इति नियमात्। दिक्सङ्ख्ये संज्ञायाम् इत्यनेन तत्र अयं नियमः अस्माभिः पूर्वं पठितः एव वर्तते। दिग्वाचकः शब्दः सङ्ख्यावाचकश्च शब्दः समर्थेन सुबन्तेन तदैव समस्यते यदि संज्ञा गम्यमाना भवति। एवं खलु? यथा सप्तर्षिः अथवा सप्तर्षयः इति उदाहरणं यथा अस्माभिः पठितं तद्वत्। एवं किल? ततः नाम अयं प्रकारः अपि समासस्य अत्र आश्रयितुं न शक्यते। द्वितीयः प्रकारः अपि निषिध्यते। कः सः? अग्रे कथयति तं द्वितीयं प्रकारं। नापि तिस्रः विद्याः अधीते वेद वा इति तद्धितार्थे द्विगुः। खलु? तद्धितार्थे द्विगुः अपि कर्तुं न शक्यते। कुतः? कथयति तथा सति तद्धितस्य द्विगुनिमित्ततया द्विगोर्लुगनपत्तेति लुगापत्तेः। नाम एवं रीत्या यदि तद्धितार्थे द्विगुः कृतः अत्र, तर्हि द्विगोर्लुगनपत्ते इत्यनेन उत्पन्नस्य तत्र लुगेव भविष्यति। अस्माकं तु तत्र अणः श्रवणमपेक्षितं, ठकः नापेक्षितं। तत् सत्यं, तस्य तु वादः अधुना क्रियमाणः वर्तते, परन्तु अणः तु श्रवणं भवतु खलु। तर्हि यदि प्रकृते द्विगुसमासः आश्रितः तर्हि अणपि न स्थास्यति। कुतः? द्विगोर्लुगनपत्ये इत्यनेन तस्य लोपत्वात्। अग्रे कथयति तिसृणां विद्यानां समाहारः इति द्विगुरप्यत्र निर्बाध एव। आम्, तिसृणां विद्यानां समाहारः इति द्विगुः तु कर्तुं शक्यते। एवं खलु? समाहारद्विगुः कर्तुं शक्यते, तद्धितार्थद्विगुः न कर्तुं शक्यते। समाहारद्विगौ
त्रिविधः इति त्रिविध इति शब्दः सेत्स्यते त्रिविधम् इति एवं खलु यतः समाहारे नपुंसकत्वमेव भवति अतः अथवा या पूर्वं मया उक्तिः उक्ता मया नाम मया व्याख्यात्रा या प्रथमा उक्तिः उक्ता का शाकपार्थिवादीनाम् इति आश्रित्य त्रिविधा विद्या त्रिविद्या इत्येवं विग्रहः उचितः वस्तुतः व्याख्यात्रा न एषा युक्तिः उक्ता एषा युक्तिः तु मूले ग्रन्थकारेण उक्ता वर्तते अतः तत्र उत्तरपदलोपसमासाश्रयणेन तत्र त्रिविधा इति रूपं साध्य क्षन्तव्यः त्रिविद्या इति रूपं साध्यते त्रिविधा विद्या त्रिविद्या अर्थात् विधा इति उत्तरपदस्य लोपाश्रयणेन कथयति ताम् अधीते वेद वा त्रैविद्यः तर्हि तत्र तां त्रिविद्याम् अधीते पठति यः सः त्रिविद्यः इति रूपं साधनीयं तर्हि त्रिविद्या इति शब्दात् आदौ विद्यालक्षणकल्पान्तात् चेति वक्तव्यम् इत्यस्मात् इत्यनेन वार्तिकेन ठक् प्राप्तः परन्तु प्रकृतवार्तिकेन तस्य ठको बाधः कृतः नाम विद्यान्तात् न अतः तत्र तदधीत नाम तदेव औत्सर्गिकः अण एव भवति इत्यर्थः अतः तत्र विद्या नाम त्रिविद्या अण आदिवृद्धिः त्रैविद्या इति आदिवृद्धौ त्रैविद्या अण ततः आलोपः त्रैविद्य सुप्रत्ययः सस्य ऋत्वविसर्गे सति त्रैविद्यः इति रूपं सिद्धं भवति सम्यक् इति तत्र एकः प्रयोगः सिद्धः अन्यानि अपि उदाहरणानि तत्र साधनीयानि खलु न दत्तानि एव सन्ति पश्यन्तु द्वितीयम् उदाहरणं तत्र वर्तते न इदं तु अन्तिमम् उदाहरणम् ओहो अस्माभिः तु प्राक्तनानि उदाहरणानि न दृष्टानि एव आङ्गविद्यः क्षात्रविद्यः धार्मविद्यः अतः अङ्गविद्याम् अधीते अथवा वेत्ति सः आङ्गविद्यः सम्यक् प्रथमः शब्दः तु वार्तिके अङ्ग एव अस्ति खलु अङ्गक्षत्रधर्मत्रिपूर्वात् इति तदनन्तरं क्षत्रविद्याम् अधीते वेत्ति वा क्षत्रविद्यः एवं खलु तदनन्तरं धर्मविद्याम् अधीते वेत्ति वा धार्मविद्यः इति एवं किल एते विशिष्टाः प्रयोगाः सन्ति तदनन्तरम् अस्माभिः यः विचारः कृतः सः कः त्रिविधा विद्या त्रिविद्या तामधीते वेद वा त्रैविद्यः एवं रीत्या तत्र सङ्गतिः अस्माभिः ज्ञातव्या इति समीचीनं व्याख्यात्रा साक्षात् एकमेव उदाहरणमुक्तं यस्मिन् विशेषः दृष्टः तेन अन्यानि उदाहरणानि अविशेषान् नोक्तानि तानि अधुना अस्माभिः साधितानि भवतु नाम चिन्ता नास्ति अतः एवं रीत्या अस्माभिः साधितं भवतु ततः परम् अग्रे वार्तिकान्तरम् अस्ति तद्वार्तिकं द्रष्टव्यं किमस्ति पश्यन्तु आख्यानाख्यायिकेतिहासपुराणेभ्यश्च इति वार्तिके द्वे पदे स्तः आख्यानाख्यायिकेतिहासपुराणेभ्यः इति एकं पदं वर्तते पञ्चमीविभक्तेः बहुवचनान्तं च इति अव्ययपदं वर्तते अतः तत्र आख्यानाख्यायिकेतिहासपुराणेभ्यः इति पञ्चमी विभक्ते क्षन्तव्यः तत्तु उक्तमेव विग्रहः द्रष्टव्यः आख्यानञ्च आख्यायिका च इतिहासश्च पुराणञ्च आख्यानाख्यायिकेतिहासपुराणानि तेभ्यः आख्यानाख्यायिकेतिहासपुराणेभ्यः एवं रीत्या विग्रहः कर्तव्यः च इति उक्तं ठकः अनुवृत्तिः भवति सूत्रात् नाम कृतूक्तात् सूत्रान्तात् ठक इत्यस्मात् एवं तर्हि कः नाम तत्र अस्माभिः कथं तस्य शब्दस्य
तत्र नाम अस्य वार्तिकस्य अर्थः कथं कर्तव्यः तदर्थं व्याख्यातारं पश्यन्तु। आख्यान आख्यायिका इतिहास पुराण एभ्यः चत्वारः खलु एते शब्दाः एभ्यः चतुर्भ्यः उक्ते अर्थे चतुर्भ्यः इति मया उच्यमानं वर्तते व्याख्यायां नास्ति अस्तु तर्हि एभ्यः उक्ते अर्थे ठग् वक्तव्यः इत्यर्थः नाम ठक् प्रत्ययः वक्तव्यः। उक्तः अर्थः कः तदधीते तद्वेद इत्यस्य उक्तः अर्थः समीचीनम्। ततः अग्रे कथ्यते इदानीम् अग्रे किञ्चित् व्याख्याता आख्यानशब्दस्य कोऽर्थः आख्यायिका इति शब्दस्य कोऽर्थः इतिहासशब्दस्य कोऽर्थः पुराणशब्दस्य च कः अर्थः तद् किञ्चित् विवरणं कुर्वन्नस्ति। अतः कथयति किं तत्र आख्यानशब्देन आख्यायिकाशब्देन च आख्यानविशेषवाचिनः आख्यायिकाविशेषवाचिनश्च ग्रहणं नाम आख्यानशब्दः न गृह्यते अत्र न च आख्यायिका इति शब्दः गृह्यते एवं खलु। अत्र आख्यानवाचकः शब्दः गृह्यते अपि च आख्यायिकावाचकः शब्दः गृह्यते तद् उदाहरणे स्पष्टं भविष्यति। केचन शब्दाः आख्यानवाचकाः भवन्ति केचन शब्दाः आख्यायिकावाचकाः भवन्ति परन्तु किं नाम आख्यानं का च नाम आख्यायिका तदपि खलु ज्ञेयम्। अतः तत्र उच्यते इतिहासपुराणशब्दयोस्तु शब्दयोरेव ग्रहणम् आख्यानम् आख्यायिका इति अग्रे वदिष्यति परन्तु इतिहासपुराणविषये अपि आदौ स्पष्टतां कुर्वन्नस्ति। इतिहासपुराणशब्दयोस्तु स्वरूपयोरेव ग्रहणम् इतिहासपुराणशब्दयोस्तु अत्र इतिहासवाचकः कश्चन शब्दः भवति वा अथवा स्वीक्रियते वा इति नास्ति अथवा पुराणवाचकः कश्चन शब्दः अत्र न स्वीक्रियते न इतिहासवाचकः शब्दः भवितुमर्हति परन्तु तद्वाचकः शब्दः न स्वीक्रियते अत्र परन्तु इतिहासशब्दस्य स्वं रूपमेव स्वीक्रियते इत्यर्थः। एवं पुराणशब्दस्यापि स्वं रूपमेव स्वीक्रियते इत्यर्थः। अतः स्वरूपयोर् एव ग्रहणं तत्र भवति इत्यर्थः। आख्यानस्य स्वरूपस्य ग्रहणं न भवति न च आख्यायिकाशब्दस्य स्वरूपस्य ग्रहणं भवति कुतः व्याख्यानात् अग्रे ज्ञास्यते। इदानीं कथयति किं नाम आख्यानम् इति तद्विषये कथयति। आख्यानं नाम कथाप्रबन्धः इति एवं किल कथायाः प्रबन्धः कथाप्रबन्धः यस्मिन् भवति तद् आख्यानम् इत्युच्यते अथवा कथाप्रबन्धः एव आख्यानं भवति इति एवं किल। अग्रे कथयति आख्यायिकोपलब्धार्थः पुराणं पञ्चलक्षणम् इत्यमरः। आदौ आख्यानम् उक्तवान् आख्यानं किं भवति आख्यानं नाम कथाप्रबन्धो भवति। इदानीम् अग्रे कोशस्य प्रामाण्यं प्रदाय कथयति आख्यायिका अर्थात् उपलब्धार्थ अहं भवतां कृते कोशवाक्यस्य व्याख्यानं कथयन् अस्मि अस्तु वा। आख्यायिका तत्र अर्थात् उपलब्धः अर्थः यस्याः सा उपलब्धार्थः सा आख्यायिका इत्युच्यते। पुराणं तु पञ्चलक्षणं नाम पञ्चलक्षणानि यस्मिन् सङ्घटन्ते तत्पुराणम् इत्युच्यते इत्यमरः इति अमरकोशे तत्र वर्तते। अग्रे उच्यते इतिहासः पुरावृत्तम् इति नाम पूर्वं वृत्तं प्रवृत्तं पुराकाले यत् सः इतिहासः इत्युच्यते। एवञ्च व्याख्यानमाध्यमेन अथवा कोशप्रामाण्यमाध्यमेन आख्यानशब्दस्य आख्यायिकाशब्दस्य इतिहासशब्दस्य पुराणशब्दस्य च अर्थः किञ्चित् उक्तः। तत्र पुराणविषये किञ्चित् नाम कानि तानि पञ्चलक्षणानि इति विषये किञ्चित् अधुना अग्रे कथयन् अस्ति। किं कथयति सर्गश्च प्रतिसर्गश्च
वंशमन्वन्तराणि च वंशानुचरितं चेति पुराणं पञ्चलक्षणम्। यत्र सर्गः भवति प्रतिसर्गो वा भवति, सर्गः भवति प्रतिसर्गश्च भवति, वंशं भवति, मन्वन्तराणि भवन्ति, वंशानुचरितानि च यानि यत्र भवन्ति, यस्मिन् ग्रन्थविशेषे भवन्ति, सः ग्रन्थविशेषः पुराणम् इत्युच्यते। नाम इमानि पञ्चलक्षणानि पुराणानि पुराणस्य वर्तन्ते इत्यर्थः। समीचीनम्। इदानीं प्रकृते कः नाम सर्गः, कः नाम प्रतिसर्गः, वंशम् अपि च मन्वन्तरादिकं कथं विभक्तं भवति, अथवा कस्य भागस्य पुराणेषु नाम मन्वन्तरं वंशं वा भवति, अथवा तत्र वंशानुचरितं किं भवति, एतदर्थं पौराणिकं वाङ्मयं सकृत् द्रष्टव्यं। सम्यक्। तर्हि इदं पुराणलक्षणं भवति। अस्तु, तर्हि चतुर्णामपि अर्थान् उक्त्वा कस्य स्वस्य रूपस्य ग्रहणं भविष्यति, कस्य वा अर्थस्य ग्रहणं भविष्यति इति सर्वं स्पष्टीकृत्य व्याख्याता अधुना अग्रे उदाहरणानां विषये चर्चां करोति। किं कथयति? तत्र आख्यानात् उदाहरति। नाम आख्यानवाचकात् उदाहरति। किमुदाहरति? यवक्रीतमिति। एवं किल? तर्हि पश्यन्तु, उदाहरणं पश्यन्तु। मूले किमुक्तं? यवक्रीतम् अधिकृत्य कृतम् आख्यानम् उपचारात् यवक्रीतम् इत्युच्यते खलु? एवं खलु? मूले एव सर्वं स्पष्टम् अस्ति। यवक्रीतम् अधिकृत्य कृतम् आख्यानम्। एवं खलु? यवक्रीतः कश्चन विषयविशेषः, तमधिकृत्य यद्व्याख्यानं कृतम्। एवं खलु? तद् आख्यानमपि तत्र यवक्रीतम् इत्येव भवति। तत्र यवाः नाम धान्यविशेषः, तेषां क्रीतम् अर्थात् क्रयणम् इति। तर्हि यवानां क्रयणविषयम् अधिकृत्य यद् आख्यानं कृतम्, आख्यानं नाम कथाप्रबन्धः, काचित् कथा तथा उपनिबद्धा यस्यां यवक्रयणविषयः अस्ति, अथवा यवक्रयणविषयप्रधाना सा कथा वर्तते, अथवा तादृशी सा कथा, अथवा तादृशः सः कथाप्रबन्धः यवक्रीतम् इत्युच्यते, अथवा तद् आख्यानं यवक्रीतम् इत्युच्यते। एवं खलु? अतः यवक्रीतम् अधिकृत्य कृतम् आख्यानम् अपि उपचारात् यवक्रीतम् एव भवति। नाम तत् यवक्रीतम् अधिकृत्य यद् आख्यानं कृतं तदपि यवक्रीतमेव। कुतः? लक्षणया। उपचारात् अर्थात् लक्षणया इत्यर्थः। अतः तदुच्यते। अतः आख्यानवाचकः शब्दः कः लब्धः अस्माकं सविधे इति चेत् यवक्रीत इत्येव। तदधीते वेत्ति वा यावक्रीतिकः। नाम तत् यवक्रीतम् आख्यानं यः अधीते अथवा वेत्ति, यः जानाति, सः यावक्रीतिकः भवति। अतः यवक्रीत इत्यस्मात् शब्दात् आख्यानाख्यैके इतिहासपुराणेभ्यश्चित्यनेन वार्तिकेन ठक् प्रत्ययः। यवक्रीत ठक् ठस्य इकादेशः। यवक्रीत इक आदिवृद्धिः। यावक्रीत इक भत्वात् अलोपः। यावक्रीत इक यावक्रीतिक सुप्रत्ययः सस्य रुत्वे विसर्गे सति। यावक्रीतिकः इति तत्र उदाहरणं सिद्धं भवति। समीचीनम्। इति तु आख्यानवाचकात् तत्र तदधीते तद्वेद इत्यस्मिन् अर्थे ठकः उदाहरणम्। इदानीम् आख्यायिकावाचकात् शब्दात् तदधीते अथवा सुबन्तात् इति वक्तव्यं वस्तुतः। सुबन्तादेव तद्धिताः भवन्ति। अतः आख्यायिकावाचकात् सुबन्तात् तदधीते तद्वेद इत्यस्मिन् अर्थे उदाहरणम् अग्रे उच्यते। व्याख्याता कथयति आख्यायिकायाः उदाहरति वासवदत्ताम् इति।
मूले द्रष्टव्यं किं वासवदत्ताम् अधिकृत्य कृता आख्यायिका वासवदत्ता इति एवं खलु वासवदत्ताम् अधिकृत्य कृता या आख्यायिका आख्यायिका नाम का तत्पूर्वमुक्तमेव उपलब्धार्था एवं किल आख्यायिका अर्थात् उपलब्धार्था इति तर्हि तदेव वासवदत्ताम् अधिकृत्य कृता आख्यायिका या सा वासवदत्ता इत्येव भवति कथं वासवदत्ता इत्येव भवति इति तत्र प्रक्रियाक्रमं दर्शयति एवं खलु तत्र मूले पश्यन्तु अधिकृत्य कृते ग्रन्थे इति एवं किल तत्र उच्यते अधिकृत्य कृते ग्रन्थे इत्यर्थे वृद्धाच्छः वासवदत्ता इति शब्दः वृद्धसंज्ञकः अस्ति खलु अतः अधिकृत्य कृते ग्रन्थे इति अर्थः अग्रे पठिष्यते अस्माभिः एवं किल अयम् अर्थः अग्रे पठिष्यते परन्तु तदेव अधिकृत्य कृते ग्रन्थे इत्यस्मिन् अर्थे नाम तदधिकृत्य अथवा किमपि अधिकृत्य कृते ग्रन्थे इति अर्थे तत्र यथाविहितं प्रत्ययः भवति अतः अत्र वृद्धाच्छः इत्यनेन छप् प्रत्ययः प्राप्तः कस्मात् वासवदत्ता इत्यस्मात् शब्दात् कस्मिन् अर्थे वासवदत्ताम् अधिकृत्य कृता आख्यायिका आख्यायिका एकः ग्रन्थविशेषः खलु एवं किल अतः तस्मिन् अर्थे प्रकृते छप् प्रत्ययः वृद्धाच्छः इत्यनेन प्राप्तः कस्मिन् अर्थे अधिकृत्य कृते केन सूत्रेण अधिकृत्य कृते ग्रन्थे इत्यनेन सूत्रेण इत्यर्थः सम्यक् अतः तत्र कथयति अग्रे उक्तस्य लुवाख्यायिकाभ्यो बहुलम् इति लुप् लुग्वक्तव्यः इति कथयति न लुग्वक्तव्यः तु अग्रिमः विषयः आगतः लुग्वक्तव्यः तु इतोपि अग्रिमः विषयः वर्तते अस्तु ततः पूर्वं मूले उच्यते किं लुवाख्यायिकाभ्यो बहुलं नाम आख्यायिकावाचकेभ्यः शब्देभ्यः तत्र लुप् भवति नाम अधिकृते कृते ग्रन्थे इत्यस्मिन् अर्थे तस्य लुप् भवति इत्यर्थः खलु छप् प्रत्ययः यः आगतः तस्य छप् प्रत्ययस्य लुप् भवति नाम लोपः भवति इत्यर्थः तर्हि किं वासवदत्ता इत्येव अवशिष्टं खलु अन्यथा वासवदत्तीया इति भवति स्म परन्तु आख्यायिकावाचकेभ्यः विहितः यदि छप् प्रत्ययः तर्हि तस्य लुप् मन्तव्यः सम्यक् तर्हि छप् प्रत्ययस्य लुप् जातः तर्हि वासवदत्ता इति इति अर्थः लब्धः तर्हि आख्यायिका या वर्तते तस्याः नाम किं वासवदत्ता इत्येव खलु वर्तते नाम अतः ताम् अधीते वेत्ति वा नाम वासवदत्ताख्यां तत्र आख्यायिकां नाम या आख्यायिका वर्तते काचित् आख्यायिका वर्तते तस्याः नाम वासवदत्ता वर्तते कुतः वासवदत्ता वर्तते यतः वासवदत्ताम् अधिकृत्य सा रचिता वर्तते अतः तां वासवदत्ताम् अधीते वेत्ति वा इत्यस्मिन् अर्थे वासवदत्ता अम् इति सुबन्तात् ठक् प्रत्ययः केन आख्यानाख्यायिके इतिहासपुराणेभ्यश्च का स्थितिः जायते वासवदत्ता ठक् ठकः इकादेशः वासवदत्ता इका वासवदत्ता इका इत्यवस्थायां तत्र वासवदत्ता इत्यत्र यः आकारः तस्य भत्वात् लोपः वासवदत्त् इक वासवदत्तिका इति रूपं सिद्धं भवति तदेव च मूले प्रदत्तं पश्यन्तु वासवदत्तिकः इति समीचीनम् इति आख्यानवाचकेभ्यः ठकः उदाहरणमपि दृष्टम् आख्यायिकावाचकेभ्यः अपि ठकः उदाहरणं दृष्टम् अधुना तत्र अग्रे इतिहासशब्दात् इतिहासवाचकः शब्दः न गृह्यते इतिहासशब्दस्य तु संरूपमेव गृह्यते कुतः व्याख्यानात् व्याख्यानं च लक्ष्यं दृष्ट्वा भवति अस्तु एवञ्च अग्रे ऐतिहासिकः कथं विग्रहः इतिहासम् अधीते वेत्ति वा यः सः ऐतिहासिकः भवति
एवमेव तदेव इतिहास इति सुबन्तात् ठक् प्रत्ययः आदिवृद्धिः ऐतिहास इक भत्वात् अकारलोपः ऐतिहासिक इति सिद्ध्यति। एवं पौराणिकः पुराणम् अधीते वेत्ति वा इति पौराणिकः इति रूपं सिद्धं भवति इति। समीचीनं। ततः अग्रे अत्र पुनः किञ्चन वार्तिकं वर्तते। तद्वार्तिकम् एवम् आम्। अपि च एकः विषयः अत्र वक्तव्यः। रुबाख्यायिकाभ्यो बहुलम् इति मम सविधे यत् पुस्तकमस्ति तत्र वार्तिकसङ्ख्या न लिखिता वर्तते। तत्र भाष्यं दृष्ट्वा मया वार्तिकसङ्ख्या भाष्यस्था तत्र चिता वर्तते। सा सङ्ख्या भवति 5495 इति। तस्याः वार्तिकसङ्ख्या सा तत्र ज्ञातुं शक्यते। ग्रन्थान्तरे कदाचित् तस्य वार्तिकस्य सङ्ख्या यदि अस्ति तर्हि ततः अपि भवन्तः द्रष्टुं शक्नुवन्ति। भवतु नाम। अग्रे इदानीं वार्तिकम् अत्र पश्यामः। अग्रिमं वार्तिकं भवति सर्वादेः सादेश्च लुग् वक्तव्यः इति। कथं विग्रहः सर्वादेः इति। तत्र पञ्चमी विभक्तेः एकवचनं सर्व आदौ यस्य सः सर्वादिः तस्मात् सर्वादेः पञ्चमी एव स्यात्। अग्रे उदाहरणं दृष्ट्वा ज्ञास्यते पञ्चमी वा षष्ठी वा इति। सादेश्च स आदिः यस्य सः सादिः तस्य अथवा तस्मात् सादेः लुग् वक्तव्यः। लुक् इति प्रथमान्तं वक्तव्यः इति प्रथमान्तम्। अस्तु। व्याख्यातारं पश्यन्तु सः कथं वार्तिकस्य अर्थं कुर्वन् अस्ति इति। किं कथयति? लुग् वक्तव्यः इति नाम उक्तप्रत्ययस्य इति शेषः नाम यः प्रत्ययः उच्यते तस्य इत्यर्थः। तर्हि तत्र उच्यते सर्ववेद इति नाम अणो लुकि क्षन्तव्यः लुग् वक्तव्यः उक्तप्रत्ययस्य नाम कः प्रत्ययः उक्तः वर्तते? ठक्। ठकः खलु अनुवर्तनम् अत्र वर्तते। अतः तादृशः यः शब्दः यः सर्वादिः वर्तते अथवा सादिः वर्तते तादृशस्य सर्वादेः सादेः वा शब्दस्य तत्र शब्दात् यः ठक् प्रत्ययः प्राप्तः भवति तस्य ठकः लुक् वक्तव्यः। ठकः वा अथवा यथा यथं प्राप्तस्य लुक् वक्तव्यः इत्यर्थः खलु। तदधीते तद्वेद सामान्यतया तु औत्सर्गिकः अण एव वर्तते। एवं किल? तदधीते तद्वेद इत्यस्मिन् अर्थे यः प्रत्ययः एतावत्पर्यन्तम् अस्माभिः पठितः सः ठगेव इति न अणपि भवितुम् अर्हति यः कोऽपि। अतः तस्य सः प्रत्ययः यदि तादृशात् शब्दात् विहितः वर्तते यः शब्दः सर्वादिः वर्तते अर्थात् यस्य पूर्वपदं सर्व इति वर्तते अथवा सादिः वर्तते अर्थात् यस्य पूर्वपदं स इति अस्ति तर्हि तादृशान्तात् शब्दात् तत्र ठक् प्रत्ययः भवति क्षन्तव्यः लुक् भवति नाम तदधीते तद्वेद इत्यस्मिन् अर्थे विहितस्य प्रत्ययस्य एव लुक् भवति इत्यर्थः। एतावदुक्त्वा ततः उदाहरणं प्रस्तौति। किम्? लुग् वक्तव्यः नाम उक्तप्रत्ययस्य इति शेषः इति उक्त्वा कथयति सर्ववेद सर्वस्य वेदः सर्ववेदः अथवा सर्वे सर्वश्चासौ वेदश्च सर्ववेदः इत्यपि खलु भवितुम् अर्हति। सर्ववेदम् अधीते वेत्ति वा इत्यस्मिन् अर्थे तदधीते तद्वेद इत्यस्मात् सूत्रात् अणप्रत्ययः प्राप्तः अणप्रत्ययः विहितः भवति परन्तु तस्य
कथयति अग्रे अणोलुखि आदिवृद्धिभावः नाम तस्य अणः एतेन वार्तिकेन केन सर्वादेः सादेश्च लुग् वक्तव्यः एतेन वार्तिकेन लुगेव भवति सम्यक् अतः आदिवृद्धिरपि न भवति इत्यर्थः अतः सर्ववेदः सर्वश्चासु वेदश्च सर्ववेदः सर्ववेदम् अधीते वेत्ति वा सोऽपि सर्ववेदः इत्येव अर्थः सम्यक् अत्र उत्तरपदत्वेन वेदशब्दः एव इति नास्ति सर्वं व्याकरणम् अधीते वेत्ति वा सर्वव्याकरणः एवमपि प्रयोगः ज्ञातव्यः कुतः सर्वादिः सह शब्दः जातः अतः एवं किल एवञ्च अग्रिमम् उदाहरणं दत्तं मूले किं सर्वतन्त्रः अस्तु इतः अग्रे द्रक्ष्यामः यतः अत्र सन्ति केचन अन्येपि तत्र विशेषाः ते अग्रिमपाठे द्रक्ष्यन्ते सर्ववेदः इति एतावत्पर्यन्तम् इदम् अस्मिन् पाठे भवतु अतः अत्रैव उपसंहरणं क्रियते मङ्गलं क्रियते मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते नमः सर्वेभ्यः श्रोतृभ्यः एवञ्च एतावता तद्धितेषु रक्ताद्यर्थकप्रकरणस्यास्य एकविंशः पाठः सम्पन्नतां गतः अग्रिमे पाठे प्रकृतविषयम् अनुसरन्तः पुनः उपस्थिताः भविष्यामः।